श्रीपुरुषोत्तमकवचम्। ऋषय ऊचुः। अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच। पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारोप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे। मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः। मुच्यते वारिधो मज्जन् वायते चापरान्नपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः। अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच। पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं। ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः। मुच्यते वारिधो मज्जन् वायते चापरान्नपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे शुचिष्मतीं। पप्रच्छ पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां। तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं। ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः। प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा। दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं। सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे। मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः। कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारोप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। 14 महारत्ना भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं। जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वदस्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं। पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां। तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे। दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः। मुच्यते वारिधो मज्जन् वायते चापरान्नपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां। यमुनेति च विख्यातां देवतां चे सुचिष्मतीं। पप्रच्छ पितरं सा च कः परो वा परो यतः। कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां। तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं। ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः। प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा। दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं। सारोप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे। मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। 14 महारत्न भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः। अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच। पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे सुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकार सः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। 14 महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधो मज्जन् वायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः। अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच। पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे शुचिष्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष। ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारोप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे। मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवीकान्ते मज्जतां भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः। मुच्यते वारिधो मज्जन् वायते चापरान्नपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता सुषुवे सुतां यमुनेति च विख्यातां देवतां चे शुचिष्मतीं। पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेष। ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं। तपसा भवति देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारोप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे। मम लोके सरिद्रोपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवेकान्ते मज्जतं भुक्तिमुक्तयः। भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो। विवस्वन्तमनुज्ञाप्य सा गता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्तयनं भव्यम् आयुष्यं हरिभक्तिदं। पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः। भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रियाः। कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्ना भोक्ता भवति पाठकृत्। महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषः शस्त्रैः कृत्याभिश्च ग्रहैरपि। भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः। मुच्यते वारिधो मज्जन् वायते चापरान्नपि। स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। श्रीशाण्डिल्यसंहितायां पुरुषोत्तमकवचं पुरुषोत्तमार्पणमस्तु।